హలో ఫ్రెండ్స్, మన తిరుమల దేవుని కడపలో ఈరోజు మొదటిగా ఉత్సవాలు జరుగుతున్నాయి. అంకురార్పణ పూజలు జరుగుతున్నాయి. మనము చూద్దాం రండి ఫ్రెండ్స్.
ఏం రాదు ఎర్రగా వస్తుంది తీసి మళ్ళీ అట్లే పెడతా ఆఫీసర్ నాది ఆ కంకణ టైంలో ఆఫ్ చేసుకోవచ్చు అంత చీకట్లో చేసుకుంటే బాగుంటుంది చెప్పిన సింగల్ వాళ్ళు Hare
परिवाराय श्रीमते सुरहनाय नमः परिवाराय श्रीमते सुरहनाय नमः परिवाराय श्रीमते सुरहनाय नमः परिवाराय श्रीमते सुरहनाय नमः ओम गन्धद्वारान्तराधया नित्यपुत्राङ्गलेशे देवं सर्वभूतानां स्वामिनो भक्तये श्रियं परिवाराय श्रीमते सुरहनाय नमः ओम प्रतिपदश्रेणिगेहनाय नमः ओम परमस्वरूपाय नमः ओम गिरिभयस्थानकारणाय नमः ओम जगदवस्थानकारणाय नमः ओम निखिलदुष्कर्मकर्हणाय नमः ओम सत्यज्ञाय नमः गिरियस्ते सुरहनाय नमः ओम गिरियस्ते सुरहनाय नमः नानाविधवैकल्पपुष्पाणि समर्पयामि ओम द्रापयामि ओम मूर्धानन्दिवाय गुरुहयाये प्राणनमताय दानमत्यं हरिओं संग्रामजनानामादन्नामात्रं जयं तदेवाः आख्यानविद्युत् हरिवं श्रीहयामि भक्तगुरुं निवेदयामि ओम आपः आपसन्तु गन्धाः पवित्रेण विदर्शने यप्रोदासुमातुमा पुनन्तुमा देवजनाः पुनन्तमनमोधया पुनन्त विश्व आयवः नातवेद पवित्रवतो पवित्रेण गुणाहिमा शुक्रेण देवगीर्यते अग्नेन तत्त्वार्थो गुणना एते पवित्रमर्षिरे अग्ने विदुरमन्तः ब्रह्मदेव मुनिमहे उभाभ्यां देवसवितः पवित्रेण समयकजा इदं ब्रह्म मुनिमहे वैश्वदेवे पुनदेवेभ्यागात् यस्मै तस्मै धर्मो वेदपुरुषाः श्रीरामचन्द्रस्वभाद्येषु वैश्वस्यामप्रयोजयेन वैश्वानरो लक्ष्मीधर्मा पुनातो मातः प्राणेन शिरोमयोभूः या पृथिवी वैश्वानरोभिः सुधाकरे यज्ञेनापुनीता भगवत्यस्तविधर्तुभिः वरषष्ठैर्देवमन्वभिः अग्ने दक्षे पुनाहिमा येन देवा पुनता येनापो दिव्यङ्कषः येन दिव्येन ब्रह्मणा इदं ब्रह्ममुनिमहे यः पावमानीरध्येते ऋषिभिः संवृतकं रसं सर्वभूतभूतमश्नावे स्वधिरं मातरिष्वना पावमानीर्यो अध्येते ऋषिभिः संवृतकं रसं तस्मै सरस्वती विहे क्षीरकं सर्पिर्मधुरकं पावमाने स्वस्तिः सुजभाधिपतिस्पतिः ऋषिभिः संहृतो रसः ब्राह्मणे समलोहितः पावमाने त्रिशङ्करः यान् लोकमधोमवं कामान् समर्थयन्तु नः देवै देवै समाभृताः
ब्राह्मणे सकलयोहितो येन देवा पवित्रेण आत्मानं वदते सदा येन सहस्रधारेण आवमान्यं वदन्तु मा राजापत्यं पवित्रम् जलोद्यामयो हिरण्मयः येन ब्रह्मविदो भयः भूतं ब्रह्मणीमहे इन्द्रस्वदेते समापुनातो सोमसञ्चयवर्णस्वैत्या यमोराजा ब्रह्मणाभिपुनात्मा जातवेदा भोक्तेन्द्यापुनातो ॐ भूर्भुवस्सुवः तच्छयोराप्रणीमहे गातुं यज्ञपदये देवी देवी स्वस्तिरस्तुनः हस्तमारुषे चन्द्रदुष्पदे ॐ शान्ति शान्ति शान्तिः कुम्भमुत्थाप्य अर्घ्यजलं गर्गजलेन सम्पूज्य शान्तिः अस्तु बुद्धिः अस्तु बुद्धिः अस्तु अविष्णम् अस्तु आयुष्यम् अस्तु आरोग्यम् अस्तु धान्याधिपतिरस्तु धान्यां कहिष्येः अस्तु परिहतम् अस्तु सर्वसम्पदा अस्तु सर्वशोभनम् अस्तु जनतानको सहस्रधारमफलविदधारमक्षेत्रमक्षेत्रम् भगवान् वासुदेवस्य अध्यासूत्रेषु ओम श्रीं श्री नमः श्रियम् आवाहयामि ओम भूः ओम भुवः ओम भुवः ओम भुवः अर्घ्यं समर्पयामि वाद्यं समर्पयामि आत्मनीयं समर्पयामि औपचारिकस्नानं ममारोहितामि योगभरतारोह्येधातना अहेरणाय लक्ष्यते योगशिवनमोदसत्सत्यभाजिगदेहः जलीर्मातरः तस्मादङ्कमापभो यस्तिष्ठया यतिर्मथा आपो जनयधाजनः आत्मीयं समर्पयामि गौरवं समर्पयामि वस्त्रेभ्यं समर्पयामि धिगन्धान् भावयामि ॐ गन्धद्वारान्तराधयामि प्रबोधिनी
श्रियप्रेमे मुखप्रिये श्रीमादेवी दुर्गा राजोऽस्मिदात्मन्यप्राकारामार्जां कृत्सां तत्त्वयन्ति वनकेश्वरां पर्ववर्णां पन्वये श्रियं चन्द्राङ्गभासानि सदां स्वरन्ति श्रियं लोके देवदृष्टावतारां रामपत्नीं शरणं प्रपद्ये लक्ष्मीर्णे रक्षणात्मावृणे आदित्यवने तपसोदजातो वनस्पतिस्थो वृक्षोऽथविल्मः तस्य समायतनमायान्तरायान्तवाक्यात् लक्ष्मीः वेदवान् देवसनकीर्तिस्वविनाशः राधर्भोजोऽश्चार्थे श्रीवेदुरक्षेत्रदासने शुक्लासामनाथे सुगन्धक्षीरमुदार्णवशायिने शेषभोगपर्यङ्काय गरुडवाहनाय वासुदेवाय नमः वेदवासदे शङ्करहरप्रद्युम्न अनिरुद्धाय धीरजवराह नृसिंहवामन त्रिविक्रम राम राम रामकृष्ण वरप्रदनमोऽस्तुते असुरदैत्य यक्षराक्षस भूतप्रेतपिशाचसिद्धयोगिनी भागिनी विनायक भूलना रेवती खंडभ्रोगमग्रहान् नक्षत्रग्रहान् अन्यांश्च महाग्रहान् हन हन दह दह पच पच मथ मथ शप शप पातय पातय आख्यात आख्यात ग्रहाण ग्रहाण आविश आविश ध्वंसय ध्वंसय त्रासय दृश्य दृश्य चक्रेण गदया भद्रेण भस्मीकुरु सहस्रार धर्ममुख्य प्रहरणायुधबाहो जय जय विजय विजय पराजिता अप्रतिहता सहस्रनेत्र प्रज्वल प्रज्वल विश्वरूप मधुसूदन महापुरुष वैकुंठ नारायण पद्मनाभ ऋषिकेश सर्वभूत वशीकरण शिल्पचक्र गदाधर सर्वासुरोत्साधना सर्वदेव महेश्वरा सर्वग्रहं वारणा सर्वयंत्र प्रबंधना सर्वदुःख प्रशमना सर्वभूत नमस्कृता सर्वभूतापरिषणा जनार्दन नमोऽस्तुते उदयमगल्यजामहे सुगन्धिं पुष्यवर्धनम् उर्वारुकविवबन्धनां प्रत्यानुवक्षेयमामृता
ముందుకెళ్ళిపో
चल आपके सांगे नमस्ते अस्तु मामाहि नमस्ते अस्तु मामाहि उद्गादेव सपने सामगायति ब्रह्मपुत्रैव सपनेषु जगुंसति स्वस्ति नः शकुने अस्तु प्रतिनः सुमना भव मध्यम